शर्मचन्दनचर्चितो जलवपुष्लम्बरा मल्लिका मालालङ्कृतकुण्डला प्रविलसन्मुक्तावली शोभिता सर्वज्ञाननिधानपुस्तकधरा रुद्राक्षमालाकरा वाग्देवी वदनाम्बुजे वसतु मे त्रैलोक्यमाता चिरम् मुखं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। नारायणं नमस्कृतं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ आषाढ़ कृष्ण एकादशी कथा। युधिष्ठिर उवाच ज्येष्ठ शुक्ल निर्जलायां माहात्म्यं वै श्रुतं मया आषाढ़ कृष्ण पक्षे तु किं नाम एकादशी भवेत् कथयिष्व प्रसादेन ममाग्रे मधुसूदनः। श्रीकृष्ण उवाच भर्तानाम् उत्तमं राजं कथयामि तवाग्रतः सर्वपापक्षयकरं भुक्तिमुक्तिप्रदायकम् आषाढस्य शीते पक्षे योगिनी नाम्ना मतः एकादशी निरुपश्रेष्ठा महापातकनाशिनी संसारार्णवमग्नानां पाररूपासनः तनिः जगत्त्रयसारभूता योगिनीति नराधिपः। कथयामि कथं तस्य पौराणी पापहारिणीम् अलकाधिपतिर्नाम्ना कुबेरः शिवपूजकः तस्यासीत् पुष्पवटुको हेममालीति नामतः तस्य पत्नी स्वरूपा च विशालाक्षिति नामतः स तस्य स्नेहसंयुक्तः कामपाशवशं गतः मानसात् पुष्पनी च या मानीयं स्वगृहे स्थितः पत्नी प्रेम समायुक्तो न कुबेरालयं गतः कुबेरो देवसदने करोति शिवपूजनं मध्याह्न समये राजन् पुष्पाणि न समीक्षते हेममाली स्वयं भवने रमते हि तया सह यच्च राष्ट्रपर्त्युवाच थकालातिक्रमोपितः कस्मान्नायति भो यच्छ हेममाली दुरात्मवान् निश्चये किरतामस्य पर्तुवाच पुनः पुनः यच्छौचुः वनिता कामुको गेहे रमते स्वेच्छया नृप तेषां वाक्यं समाकरणं कुबेरा कोपपूरितः आह्वयामास तं पुत्तूर्णं वटुकं हेममालिनं ज्ञात्वा कालात्यं सोऽपि भये व्याकुललोचनः आजगाम नमस्कृते कुबेरस्य अग्रतः स्थितः तं दृष्ट्वा धनवा क्रोधः कोपसंरक्तलोचनः पर्त्युवाच रुषाविष्टः कोपाविस्फुरिताधरः धनज उवाच रे पापं दुष्टदुर्वृत्तं कृतवान् देवहेलनम् अतो भवामि श्वित्रयुक्तो वियुक्तः कान्तया सदा अस्मत् स्थानादपद्यस्तो गच्छ स्थानमथाधमम् इत्युक्ते वचने तेन तस्मात् स्थानात् पपात सः महादुःखा विभूतश्च कुष्ठपीडितविग्रहः न वै तोयं न भक्ष्यं च वने रौद्रे लभत्यसौ न सुखं दिवसे तस्य न निद्रां लभते निशिः छायायां पीडितः तनुर्निर्धार्यत्यन्तपीडितः शिवपूजा प्रभावेण स्मृति तस्य न लोप्यते पातकेन विभूतोऽपि कर्मपूर्वमनुस्मरन् भर्ममाणस्ततो गच्छद्वैमाद्री पर्वतोत्तमम् तत्रापश्य मुनिवरं मार्कण्डेयं तपोनिधिं तस्याप्योर्विधते राजन् ब्रह्मणो दिनसप्तकम् आश्रमं स गतस्तस्य ऋषे वर्म सदा समं भवन्दे चरणौ तस्य दुरतः पापकर्मकृत् मार्कण्डेय मुनिवरो दृष्ट्वा तं कुष्ठिनं ततः परोपकरणार्थाय समाहूयेदमब्रवीत् मार्कण्डेय उवाच तस्मात् कुष्ठाभिभूतस्त्वं कुतो निन्दातरो ह्यसि इत्युक्तं पर्तुवाताथ मार्कण्डेयेन धीमतः हेममाल्य उवाच यच्छ राजस्य नुचरो हेममालीति न मतः मानसात् पुष्पनीचया मानीय पर्तेऽहं मुनेः
शिवपूजनवेलायं कुबेराय समर्पये। एकस्मिन् दिवसे कालालोपश्च विहितो मया पत्नीसौख्यप्रसक्तेन कामव्याकुलचेतसः ततः क्रोधेन सप्तोऽहं राजराजेन वै मुनेः कुष्ठाभिभूतसंजातो विभक्तं कान्तया सह अधुना तव सान्निध्यं प्राप्तोऽस्मि शुभकर्मणः शतं स्वभावतश्चित्तं परोपकरणक्षमम् इति ज्ञात्वा मुनिश्रेष्ठं साधि मां च कृतैनशम्। मार्कण्डेय उवाच त्वया सत्यमिहं प्रोक्तं न सत्यं भाषितं यतः अतो वर्तपदेशं ते करिष्यामि शुभफलम् आषाढकृष्णपक्षे त्वं योगिना वर्तमाचर अस्य वर्तस्य पुण्येन कुष्ठात् त्वं मुच्यसे ध्रुवम् इति वाक्यं मुनेः श्रुत्वा दण्डवत्पत्तो भवे उत्थापितश्च मुनीनां बहुवारतिर्महर्षितः मार्कण्डेयोपदेशेन कृतं तेन वर्तोत्तमं तद्बलतस्य प्रभावेण देवरूपो बभूवसः समोगं कान्तया लेभे बुभुजे सौख्यमुत्तमम् इदृग्विग्धं नृपश्रेष्ठं कथितं योगिनी व्रतम् 88सहस्राणि द्विजन भोजयते तुया यत्फलं समाप्नोति योगिनी व्रतकिन्नरः महापाप परशमनि महापुण्य फल फला शुचौ कृष्ण एकादशी ते कथिता योगिनी नृपः। जय जय श्री भविष्य उत्तर पुराणे श्री कृष्णार्जुन संवादे आषाढ़ कृष्ण एकादशी योगिनी महात्म्यम संपूर्णम्। उपनयतु मंगलम वा सकल जगन मंगलालय श्रीमन दिनकर किरण निबोधित नवनलिनदल निवेक्षण कृष्ण काले वर्षतु परजन्य पृथ्वी सस्सालिनी देशोऽयं स्वरायितो ब्रह्मणा सन्तु निर्भया अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः निर्धना सधना सन्तु जीवन्तु शरदं शतम् तत्रैव गंगा यमुना च तत्र गोदावरी सिन्धु सरस्वती च सर्वाणि तीर्थानि वसन्ति तत्र यत्राच्युतोदार कथा प्रसङ्गः यं वर्मा वरुणेन्द्र रुद्रमरुतास्तन्वन्ति दिव्यस्तवैर्वेदैः संज्ञपदकर्मोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यन्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ओम श्री कृष्णार्पणमस्तु। हरये नमः।